अथ 43 सर्गः। ततः स किङ्करान् हत्वा हनूमान् ध्यानमास्थितः। वनम् भग्नम् मया चैत्य प्रासादो न विनाशितः। तस्मात् प्रासादमद्यैवमिमम् विध्वंसयाम्यहम् इति सञ्चिन्त्य हनुमान् मनसा दर्शयन् बलम्। चैत्यप्रासादमुत्प्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह हरिश्रेष्ठो हनूमान् मारुतात्मजः। आरुह्य गिरिसङ्काशम् प्रासादम् हरियूथपः। बभौ स सुमहातेजाः प्रतिसूर्य इवोदितः। सम्प्रधृष्यतु दुर्धर्षश्चैत्यप्रासादमुन्नतम्। हनूमान् प्रज्वलन् लक्ष्म्या पारियात्रोपमोऽभवत्। स भूत्वा सुमहाकायः प्रभावान् मारुतात्मजः। धृष्टमास्फोटयामास लङ्काम् शब्देन पूरयन्। तस्या स्फोटितशब्देन महता श्रोत्रघातिना। पेतुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः। अस्त्रविज्जयताम् रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहम् कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः। हनूमान् शत्रुसैन्यानाम् निहन्ता मारुतात्मजः। न रावणसहस्रम् मे युद्धे प्रतिबलम् भवेत्। शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। अर्दयित्वा पुरीम् लङ्कामभिवाद्य च मैथिलीम्। समृद्धार्थो गमिष्यामि मिषताम् सर्वरक्षसा। एवमुक्त्वा महाकायश्चैत्यस्थो हरियूथपः। ननादभीमनिर्ह्रादो रक्षसाम् जनयन् भयम्। तेन नादेन महता चैत्यपालाः शतम् ययुः। गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परश्वधान्। विसृजन्तो महाकाया मारुतिम् पर्यवारयन्। ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः। आजग्मुर्वाणरश्रेष्ठम् बाणैश्चादित्यसन्निभैः। आवर्त इव गङ्गायास्तो यस्य विपुलो महान्। परिक्षिप्य हरिश्रेष्ठम् स बभौ रक्षसाङ्गणः। ततो वातात्मजः क्रुद्धो भीमरूपम् समास्थितः। प्रासादस्य महांस्तस्य स्तम्भम् हेम परिष्कृतम्। उत्पाटयित्वा वेगेन हनूमान् मारुतात्मजः। ततस्तम्भ्रामयामास शतधारम् महाबलः। तत्र चाग्निः समभवत् प्रासादश्चाप्यदह्यत। दह्यमानम् ततो दृष्ट्वा प्रासादम् हरियूथपः। स राक्षसशतम् हत्वा वज्रेणेन्द्र इवासुरान्। अन्तरिक्षस्थितः श्रीमानिदम् वचनमब्रवीत्। मादृशानाम् सहस्राणि विसृष्टानि महात्मना। बलिनाम् वानरेन्द्राणाम् सुग्रीववशवर्तिनाम्। अटन्ति वसुधाम् कृत्स्नाम् वयमन्ये च वानराः। दशनागबलाः केचित् दशगुणोत्तराः। केचिन्नागसहस्रस्य बभूवुस्तुल्यविक्रमाः। सन्ति चौघबलाः केचित् सन्ति वायुबलोपमाः। अप्रमेयबलाः केचित् तत्रासन् हरियूथपाः। ईदृग्विधैस्तु हरिभिर्वृतो दन्तनखायुधैः। शतैः शतसहस्रैश्च कोटिभिश्चायुतैरपि। आगमिष्यति सुग्रीवः सर्वेषाम् वो निषूदनः। नेयमस्ति पुरी लङ्का न यूयम् न च रावणः। यस्य त्विक्ष्वाकुवीरेण बद्धम् वैरम् महात्मना। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 43 सर्गः।